सिं न अस्त्वन्द्विपदे सं चतुष्पदे ॐ शान्तिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीपनपगामिनीं यस्यां हिरण्यं विन्ध्येयं गामस्वं वरजानहम् अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवे मुपप्पये श्रीर्मा देवेञ्जुसताम् तां सोऽस्मितां हिरण्यप्राकारामारद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि वसो नागं रूपमन्नस्यामयश्रे श्रयतां यशः कर्धमेन प्रजा भूता मयि शम्भवकर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्